कीर्ति जन्मभूमि पादपद्माय नमः सागरे नमः नमः मूर्तये नमः प्रकाशविद्यया आदिवासीजन्य नामकरणभक्ते नमः ग्रहाद्भुवाय नमः विष्णुप्रभवे नमः श्रीरामे वीरे नारायण स्वामिने नमो नमः अनादिमनपुत्र पाप्रदान तपस्यामि निरुपनाथ स्वामी ने लक्ष्मी अष्टोत्तरं చెప్తాను అమ్మవారి కుంకుమ పూజ దాంట్లో పెట్టుకోండి నమః అన్నట్లల్లా కూడా కుంకుమ పెడుతూ పూజ చేస్తుంది అమ్మవారి అష్టోత్తరం చేస్తున్నాను మీరు కుంకుమ పెట్టాలి ఓం ప్రకృత్యై నమః ఓం వికృత్యై నమః ఓం నిత్యాత్యై నమః ఓం सर्वभूतैरप्रदाते नमः ओं शुद्धाते नमः ओं विभूत्यै नमः ओं सुरभ्ये नमः ओं परमात्मिकाय नमः ओं वाच्ये नमः ओं पारयाय नमः ओं पद्माय नमः ओं सुतये नमः ओं वाहाय नमः ओं सुधाय नमः ओं सुधाय नमः ओं धन्याय नमः ओं हिरण्मये नमः ओं लक्ष्मी नमः ओं चविष्टाय नमः ओं धात्ये नमः ओं आदित्ये नमः ओं नित्ये नमः ओं दीप्ताय नमः ओं सुधाय नमः ओं वसुधारिण्ये नमः ओं कमलाय नमः कान्ताय नमः भवाय नमः अनुग्रह प्रदायी नमः प्रिय नमः गाय वल्लभाय योगाय नमः दीपाय नमः लोकशोक विनाशिने नमः धर्मदयाय नमः करुणाय नमः लोकमात्रे नमः भक्तप्रियाय नमः पास्ताय नमः नमः तत्वसुंदरीये नमः धराय नमः नमः भक्तप्रियाय नमः कमाय नमः कमलाधराय देव्ये नमः धन्ये नमः धन्ये नमः गाय नमः सुप्रसन्नाय नमः दादाधन्ये नमः प्रभाय नमः चंद्रवदनाय नमः चंद्राय नमः चंद्रसहस्राय नमः चतुर्भुजाय नमः चंद्ररूपाय नमः इंदिराय नमः इंद्रशीतलाय नमः आख्यातजनन्ये नमः विष्णुवाय नमः सुरकृत्ये नमः सत्ये नमः विमलाय नमः विष्णुजनन्ये नमः विष्टे नमः दारिद्र्यनाय नमः विलक्षण्ये नमः कान्ताय नमः प्रमल्याम्बराय नमः भास्कर्ये नमः विलवनदयाय नमः वारोहाय नमः शक्तिये नमः वसुंधराय नमः उदाराय नमः नमः धनदान नित्ये नमः सुधये नमः एलसंजाय नमः प्रदाय नमः प्रदानदाय नमः वरलक्ष्मी नमः प्रदाय नमः शुभाय नमः प्राकाराय नमः समुद्रतनयाय नमः जयाय नमः मंगलाय नमः देव्यै नमः विष्णुवक्षस्थलस्थिताय नमः प्रत्यवदनाय नमः नारायणवराश्रिताय नमः दारिद्र्यत्वन्तिन्ये नमः देव्यै नमः सर्वोत्तमवारिण्ये नमः दुर्गाय नमः महाकाल्ये नमः ब्रह्म विष्णु शिवात्मिकाय नमः त्रिकालज्ञानसम्पन्नाय नमः भुवनेश्वर्ये नाथे महादेवे श्री वीरवेंकट सत्यनारायण स्वामी नमो नमः नानाविधवरत्न पुष्पाक्षराणि समर्पयामि अక్కడ బొట్టు పెట్టుకోండి ధూపమాగ్రహయామి దీపం దర్శయామి ధూపానికి నమస్కారం చేసుకోండి అగరబత్తికి ధూపమాగ్రహయామి దీపానికి నమస్కారం చేసుకోండి హాయ్ ప్రియా తమలపాకు కలశం ప్రియా ధూప దీపాన్ని ప్రియా ఆత్మనీయం సమర్పయామి నైవేద్యం నివేదయామి అట్లా అనొద్దు పియా అట్లా అనొద్దమ్మా అక్క అక్క पुंडरीकाक्षाय नमः महाराजने नमः परमात्मेता वीरवेंकट सत्यनारायण स्वामी नमो नमः अमृतोपहार नैवेद्यं निवेदयामि ओम प्रथमाय नमः द्वितीयाय नमः तृतीयाय नमः चतुर्थाय नमः पंचमाय नमः अमृतोपहार नैवेद्यं निवेदयामि अतः नीराजनं दर्शयामि